अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः इंडोनेशिया देशस्य यात्रायाः द्वितीयं दिनम्। इंडोनेशिया देशस्य राष्ट्रपतिना समं कुर्यात् विपक्षीयाः मन्त्रणाः। तत्र संसदः संयुक्तसत्रमपि सम्बोधयेत् प्रधानमन्त्री नरेन्द्रमोदी। गृहमन्त्री अमित शाहः अद्य कुर्यात् 70 लक्षाधिक पादपारोपणाभियानस्य शुभारम्भम्। अत्रान्तरे तावत् 300 नव विद्युदीय बसयानानि समेत्य पर्यावरण संरक्षण सम्बद्धानाम् अथ जनहित सम्बद्धानां विभिन्नानां विकासकार्याणामपि भवेत् लोकार्पणम्। विदेशमन्त्री डॉक्टर एस जयशंकरः बहरीन देशस्य युवराजेन समं कृतवान् मेलनम्। द्विपक्षीयेषु सम्बन्धेषु समाचरिता वार्ता। भारत बहरीन सहभागितायाः संवर्धनाय अपि समाचरितङ्गता महत्वपूर्णा चर्चा। यूक्रेन देशस्य वायुरक्षा प्रणालेः असफलता सर्वसमक्षं समागता। रूस देशेन कृते आक्रमणे 28 जनानां मृत्युः। तावत् नाटो इत्याख्ये शिखर सम्मेलने ट्रम्प ज़ेलेन्स्की इत्येतयोः प्रस्तावित मेलनात् प्राक् संवर्धितः संघर्षः। क्रीडावार्तायां फीफा विश्वकप इत्येतस्यां प्रतियोगितायाम् अन्तिमे अवधौ ध्वस्तं गतः रोनाल्डो इत्येतस्य स्वप्नः। मेरिनो इत्येतस्य गोलपुरस्सरं स्पेन दलेन 0-1 पराजितं पुर्तगाल दलम्। तावत् रोनाल्डो इत्येतस्य विश्वचषक यात्राक्रमः अपि अवसितः। साम्प्रतं संयुक्तराज्य अमेरिका बेल्जियम दलयोः मध्ये जायमानः अस्ति स्पर्धाक्रमः। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्रिणः नरेन्द्रमोदिनः इंडोनेशिया यात्रायाः अद्य द्वितीयं दिनमस्ति। अद्यतनं तदीयं पूर्णमपि दिनम् उच्चस्तरीय कूटनीतिक समुपवेशनैः, द्विपक्षीय वार्ताभिः, विशिष्ट कार्यक्रमैः च पूर्णं तिष्ठेत्। उभयोः देशयोः मध्ये अनेक विशिष्ट सन्धिषु सहमतिः सम्भवति। अद्य प्रधानमन्त्री नरेन्द्र मोदी इंडोनेशिया देशस्य राष्ट्रपतिना प्रबोवो इत्यमुना सह द्विपक्षीयं समुपवेशनं कुर्यात्। अथ सहभागितायां सम्पन्न प्रगतेः समीक्षामपि कुर्यात्। अतः परम् उभयोः देशयोः प्रतिनिधिमण्डलस्तरीया वार्ता समाचरिता स्यात्। प्रधानमन्त्री नरेन्द्र मोदी अद्य तत्रत्यान् संसदः वक्तॄन् अपि मिले। अथ तदीयं संसदः संयुक्तसत्रमपि सम्बोधयेत्। एतस्मिन् स्वव्यस्ते कार्यक्रमकाले प्रधानमन्त्री नरेन्द्र मोदी जकार्ता नगर्यां भारतीय प्रवासी समुदायस्य विशालसभामपि सम्बोधयेत्। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी इंडोनेशिया देशस्य राजधानीं जकार्ता इत्याख्यां गतदिने प्राप्तवान्। तत्र विमानपत्तने स्वयम् उपस्थितः तत्रत्यः राष्ट्रपतिः प्रबोवो सुबियांतो इत्येषः प्रधानमन्त्रिणः मोदिनः स्वागतं समाचरितवान्। विमानपत्तनस्थले प्रधानमन्त्रिणे सैन्यसम्माननमपि प्रदत्तं गतम्। इतः पूर्वं देशत्रयस्य यात्रायाः प्रथमे चरणे प्रधानमन्त्रिणः नरेन्द्र मोदिनः विशेषविमानं यथा एव इंडोनेशिया देशस्य वायुसीमायां प्राप्तवत् तदा एव इंडोनेशिया देशस्य सम्मानप्रतीकभूतानि विशेषविमानानि स्वागतं कृतवन्ति। योद्धृविमानैः स्वागतक्रमः एषः कस्यापि देशस्य राष्ट्राध्यक्षाय प्रदीयमानस्य सर्वोच्चसम्माननस्य अथ सुरक्षायाः प्रतीकभूतः भवति। यद्धि द्वयोः देशयोः मध्ये सुदृढ रक्षा कूटनीतिक सम्बन्धान् दर्शयति। अवधेयं यत् प्रधानमन्त्री नरेन्द्र मोदी जुलै मासस्य 8 दिनाङ्कं यावत् इंडोनेशिया देशस्य यात्रायां भविष्यति। तत्रैव जकार्ता स्थले प्रधानमन्त्रिणः अभिनन्दनार्थं भारतीयः समुदायः अपि उत्साहितः दृष्टिं गतः।
विश्रामगृहं प्राप्तस्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः तत्र उपस्थितः जनसमूहः आत्मीयभावनया स्वागतं कृतः। तत्रैव जुकार्तास्थले प्रधानमन्त्रिणः स्वागताय रामायणाधारितायाः काष्ठपुत्तलिकाकलायाः प्रदर्शनमपि समाचरितं गतम्। ध्येयं यत् रामायण एक वायाङ्कुलित प्रस्तुति इत्येषा विशिष्टा हि प्रस्तुतिः इण्डोनेशिया देशे सांस्कृतिकदृष्ट्या भारतीय पौराणिककथाः प्रदर्शयति। तत्रैव प्रधानमन्त्रिणः नरेन्द्रमोदिनः समक्षम् इण्डोनेशिया देशस्य छात्रसमूहः एकः शिवस्तुतिं भरतनाट्यमिति शैल्या प्रस्तुतवान्। भवद्भिः अवधातव्यं यत् भरतनाट्यम् इत्येतस्याः नृत्यविधायाः आधारः मुख्यरूपेण देवाधिदेवस्य महादेवस्य आनन्दताण्डवः अस्ति इति मान्यते। सममेव तत्र प्रधानमन्त्रिणः समक्षं सांस्कृतिकसूत्राणां प्रदर्शनपुरस्सरम् एकः अन्यः अपि महत्त्वपूर्णः बौद्धसंस्कृतिपरः अपि प्रस्तुतिः तत्र प्रदर्शितं गतः। अत्रान्तरे विहारधर्मरत्नद्वारा त्रिरत्नख्यापकः सन्देशः अपि प्रदर्शितं गतः। गृहमन्त्री अमितशाहः अद्य दिल्ल्यां 70 लक्ष पादपारोपणाभियानस्य शुभारम्भं कुर्यात्। अनेन सहैव असौ 300 नवीनानि वैद्युत बसयानानि समेत्य पर्यावरणसंरक्षणेन जनहितेन च सम्बद्धानाम् अनेक विकासकार्याणां लोकार्पणं शिलान्यासं च कुर्यात्। तत्रैव 70 लक्ष पादपारोपणाभियानस्य अन्तर्गतं नवदिल्ली नगरपालिका परिषदः 34 स्थानेषु मेगा ट्री प्लांटेशन ड्राइव इत्येतस्य आयोजनं प्रकृत्य सहयोगं करिष्यति। एतस्मिन् विशिष्टे अभियाने नवदिल्ली नगरपालिका नगरपरिषदा पादपारोपणाय 50 सहस्राधिकाः गर्ताः प्रागेव कृताः सन्ति। रेलमन्त्री अश्विनी वैष्णवः पुरी स्थितस्य रेलस्थात्रस्य पुनर्विकासकार्यम् अथ भगवतः जगन्नाथस्य आगामि रथयात्राम् अभिलक्ष्य रेलविभागतः क्रियमाणाः सज्जताः निरीक्षितवान्। अत्र अवसरे ओडिशा राज्यस्य मुख्यमन्त्री मोहन चरण मांझी इत्येषः
भाजपादलस्य सांसदः संबित पात्रा अथ अनेके वरिष्ठाः नेतारः उपस्थिताः आसन्। अत्रान्तरे केन्द्रीय रेलमन्त्री भुवनेश्वरे नान्देड मुम्बई एक्सप्रेस इत्याख्यं रेलयानं हरितध्वज प्रदर्शनपुरस्सरं सञ्चालितवान्। तत्र वार्ताहरान् सम्बोधयन् अश्विनी वैष्णवः कथितवान् यत् पुरीनगरे आयोजयिष्यमाणे आगामि जगन्नाथरथयात्रावधौ 300 अपि अधिकं विशिष्टानि रेलयानानि सञ्चालयिष्यन्ते, येन श्रद्धालवः कथमपि समस्यां नैव अनुभवन्तु। उत्तरप्रदेशस्य अयोध्यानगरे भव्यात् श्रीराममन्दिरात् भक्तिभावेन समर्पितस्य अर्थाहरणविवादात् परं श्रीरामजन्मभूमितीर्थक्षेत्रन्यासस्य महत्वाधायि गोपनीयं च समुपवेशनम् आयोजितं गतम्। त्रिहोरावधिम् अनुष्ठिते एतस्मिन् उपवेशने न्यासे बृहत् परिवर्तनं विधातुं निर्णयाः कृतं गताः। उपवेशने अनिल मिश्र चम्पतराययोः त्यागपत्रं स्वीकृतं गतम्। यद्यपि कृष्णमोहनाय न्यासस्य कार्यकारी महासचिवस्य दायित्वं प्रदत्तं गतम्। गोविंद देवगिरिः उक्तवान् यत् न्यासस्य नियमेषु प्रावधानमस्ति यत् यदि कश्चित् न्यासी त्यागपत्रं ददाति तर्हि तत् स्वतः स्वीकृतं भवति। अतः अनिल मिश्र चम्पतराययोः त्यागपत्रं स्वीकृतं गतम्। उपवेशनात् परं न्यासिना उक्तं यत् एतस्मिन् अर्थाहरणप्रकरणे धैर्यम् अवधारणीयम्। अपराधकर्तारः कठोरदण्डभाजिनो भविष्यन्ति। न्यासस्य दायित्वप्रापणात् परं कृष्णमोहनः उक्तवान् यत् पूर्णपारदर्शितया सह न्यासं कार्यं कुर्वन् स्थास्यति। तेन उक्तं यत् समर्पितांशहरणविवादे ये के अपि दोषिणो भविष्यन्ति ते कठोरदण्डभाजिनो भविष्यन्ति। न्यासस्य पुनः उपवेशनं जुलै मासस्य 22 दिनाङ्के भवेत्। न्यासस्य कथनमस्ति यत् तावत् SIT इत्येतस्य अपि निरीक्षणप्रतिवेदनमपि आगच्छेत्। भारत बहरीनयोः सुदृढतां गच्छत्सु सम्बन्धेषु विदेशमन्त्री डॉक्टर एस जयशंकरः बहरीन देशस्य किंग इति उपाधिभूषितं हमद बिन ईसा अल खलीफा इत्यमुम् अथ प्रधानमन्त्रिणं सलमान बिन हम अल खलीफा इत्यमुं मिलितवान्। एतस्मिन् अवसरे द्वयोः देशयोः सहभागिताम् अतोपि संवर्धनाय चर्चा समभवत्। विदेशमन्त्रिणा राष्ट्रपति प्रधानमन्त्री पक्षतः अपि ताभ्यां नेतृभ्यां शुभकामनाः प्रेषिताः। विदेशमन्त्रिणा उभयोः देशयोः रणनीतिकसहभागितां नवोन्नतिं नेतुं बहरीन देशस्य नेतृत्वस्य मार्गदर्शनस्य प्रशंसा विहिता अथ तत्र निवसतः भारतीय समुदायस्य सुरक्षां कल्याणं च सुनिश्चेतुम् आभारः अभिव्यक्तः। विदेशवार्तायां रूसदेशेन गतदिने कीव स्थलं तन्निकटवर्ति क्षेत्राणि च लक्ष्यीकृत्य आक्रमणानि कृतानि। एतस्मिन् आक्रमणे 28 जनानां मृत्युः अभवत्। अत्रान्तरे यूक्रेन देशस्य वायुसेना रूस देशस्य आक्रमणानां रोधने पूर्णतः असफला जाता। इत्थं यूक्रेन देशस्य वायुरक्षा प्रणालेः असफलता सर्वसमक्षं समागता। तावत् रूस देशेन अधिकारवक्तव्यं प्रकाशितं यत् तेन कीव स्थले अथ तन्निकटेषु क्षेत्रेषु सैन्योर्जास्थात्रेषु आक्रमणानि दुरापादितानि सन्ति। तावत् नाटो इत्याख्ये शिखरसम्मेलने ट्रम्प ज़ेलेन्स्की इत्येतयोः प्रस्तावितमेलनात् प्राक् एतदाक्रमणं देशयोः मध्ये पुनः संघर्षः संवर्धितम्। क्रीडावार्तायां फीफा विश्वकप इत्येतस्यां प्रतियोगितायां स्पर्धायाः अन्तिमे चरणे रोनाल्डो इत्येतस्य स्वप्नः ध्वस्तं गतः। एतस्यां प्रतियोगितायां मेरिनो इत्येतस्य गोलपुरस्सरं स्पेन् दलेन 0-1 अंकेन पुर्तगाल दलं पराजितम्। तावत् एतेन सममेव रोनाल्डो इत्येतस्य विश्वचषकयात्राक्रमः अपि अवसितः जातः। एतस्यां पादकन्दुकप्रतियोगितायां साम्प्रतं संयुक्तराज्य अमेरिका बेल्जियम देशयोः मध्ये स्पर्धाक्रमः जायमानः अस्ति। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।